नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः इति श्लोके तत्र संवत्सरः इति विषये पूर्वं चर्चितमासीत्। संवत्सरः इति शब्दस्य कः अर्थः आसीत्, कः अर्थः चिन्तितः आसीत्? संवत्सरः वर्ष तत्र यस्मिन् सर्वेपि ऋतवः निवसन्ति इति। ऋतूनां निवासः यत्र भवति तत् संवत्सरम् इत्येवं वयं दृष्टवन्तः। पुनः किम् आसीत्? संवत्सरकोशे दृष्टवन्तः वयं का वर्ष तत्र विक्रम हम्म, संवत्सर पुनः एवं हम्म, तत्र उत्तरभारते विक्रमसंवत्सरः इति तत्र स्वीक्रियते, विक्रमसंवत् इति। दक्षिणभारते तत्र शालिवाहनसंवत् इति। हम्म, तत्र विक्रमादित्यमहाराजस्य विषये प्रायशः, अथवा अत्र शालिवाहनः इति कश्चन तस्य नाम्ना स्वीकृतम् अस्ति। तद्विषये किञ्चित् चिन्तितमासीत्। पुनः संवत्सरः इति विषये इतोपि किमपि आसीत् वा? संवत्सरः स वसंती ऋतौ यत्र, जहाँ पर ऋतु सारे ऋतु वास करते हैं, एवं संवत् इति सर्वं वयं दृष्टवन्तः। तत्र बहुविध अर्थाः तत्र सन्ति। फुल् इयर्, अ इयर्, एवं सर्वम् आसीत्। पुनः कालात्मकः इति, कालः इति विषये बहु किमपि चर्चितम् आसीत्। अद्य अग्रिम नाम व्यालः, प्रत्ययः, सर्वदर्शनः इति नामत्रयम् अस्ति। अग्रे व्यालः इति 92 नामसङ्ख्या 92। व्यालः व्यालवत् गृहीतुम् अशक्यत्वात् व्यालः, गृहीतुम पकड़ने के लिए पकड़ना मुश्किल है, इसलिए व्यालः। व्यालः इत्युक्ते सर्पः इति अत्र दत्तमस्ति। एकवारं व्यालशब्दं कोशे पश्यामः। व्याल, व्याल इति शब्दः व्यालग्राहिन् व्याल इति एकं लब्धम्। व्यालः पुल्लिङ्गस्य शब्दः, विशेषेण आसमन्तात् अलतीति, अलतीति अल पर्याप्तौ अलतीति व्यालः। अलति इत्युक्ते विशेषेण अलति व्यालः। अलति इत्युक्ते पर्याप्तः करोति इति। सर्पः श्वापदः इत्यपि अस्ति। सर्पः श्वापदः, यथा मनुः पशवश्च मृगश्चैव व्यालाश्चोभयतोदयः रक्षांसि च पिशाचाश्च मनुष्याश्च जरायुजाः। दुष्टगजः, व्यालः इत्युक्ते दुष्टगजः इत्यपि अस्ति मेदिनी कोशे। पुनः यथा माघे व्यालद्विपा यन्त्रभिरून्मदिष्णावः
कथञ्चित् कथञ्चिदाराद पथेन नि निन्यिरे चित्रकः इत्यपि अस्ति व्याघ्रः इति राजनिर्घण्टः। चीते को भी व्याल कहा जाता है, व्याघ्र को भी व्याल कभी कभी कहा जाता है। दुष्टगजः अथवा एषः सर्पः इत्यपि। राजा इत्यमरटीकायां मथुरेशः। व्यालः वि आ आङ् अल अच् इति विविध। ओ व्यालः इति शब्दस्य एवमपि अर्थः अस्ति। शठः इत्युक्ते वञ्चकः इत्यपि अर्थः अस्ति। वञ्चकः। धूर्तः इत्युक्ते मूर्खः। तत्र धूर्तः इत्युक्ते मूर्खः इत्यादि अर्थे अस्ति वञ्चकः इति जटाधरः व्यालशब्दस्य जटाधरः एवं व्याख्यानं कृतवान्। तर्हि किम् एवं धूर्तः शठः इत्येवं नामार्थः अस्ति खलु? व्यालः इति अत्र एवम् अर्थः भवति वा इत्युक्ते सर्वत्र किं समानं किम् अस्ति इति आदौ समानं गृहीतव्यं। यत् विशिष्टमस्ति तत् त्यजामः। समानं किमस्ति व्यालः इति गृहीतुम् अशक्यः इति ग्रहण करना अशक्यः। यथा वञ्चकः अपि तत्र तस्य वञ्चनं कथं भवति, सः वञ्चनं कथं करोति, तस्य कुबुद्धिं गृहीतुं कोऽपि न शक्नोति। अतः तत्र व्यालशब्दः प्रयुक्तः। किन्तु गृहीतुम् अशक्तः इत्यत्र अत्र विष्णोः अन्तः तात्पर्यं, न तु दुष्टे। दुष्ट दुष्टतन में उसका तात्पर्य नहीं है। व्यालः इत्युक्ते अत्र गृहीतुम् अशक्यः इत्येवम् अर्थे तत्र तात्पर्यम्। एवमेव अग्रेपि तत्र व्यालः सर्पः पदानि एवं सन्ति। सर्पपादकू भुज भुजग भुजंग भुज से जाने वाला। अहि भुजंगम अशी विष विषधर चक्रिन व्याला सरीसृप कुंडलिन कुंडलिन गुढ़पाद गूढ़पाद चक्षुश्रवस काकोदर फणिन् दर्वीकर। दर्वीकर इत्यपि अस्ति वा? दर्वीकरः इत्युक्ते तत्र पाचकाय अपि उच्यते। दर्वी इत्युक्ते स्पून् भवति खलु, सौट् बृहत्, यत्र पाकं कर्तुम् उपयोगं कुर्मः। स्पून् पाकादि कर्तुम् अथवा परिवेषणादि कर्तुम्, खाने को परोसने के लिए जिस चम्मच का प्रयोग करते हैं वो दरवी, उसको दरवी कहते हैं। दरवी करः मतलब उसको करने वाला एवं अपि। अत्र किमर्थं दर्वी करः न जानामि। दीर्घपृष्ठ दन् दन्दशूक बिलेशय उरग पन्नग भोगी जिह्मग पावनाशन लोहित लेलिहान द्विरसन। वो दो रसन होता है। गोकर्ण। गोकर्ण इति किमर्थमस्ति? कञ्चुकिन् कम्भीनस् फणधर हरि हरि इत्यपि नाम अस्ति, पश्यतु अत्र समानार्थकशब्दे। भोगधर भोग व्याड द्विजह्व व्याल इति। हरि द्विजह्व व्याल। एवं अशीविशो विषधरश्चक्रिव्यालः सरीसृपः कुण्डली गूढपाश्चक्षुश्रवाः काकोदरः फणी इत्येवं श्लोकः अस्ति। अवयवः सर्पशरीरं विषपूर्णा हि दंष्ट्रा। विषपूर्णा हि दंष्ट्रा। सर्पशरीर विषपूर्ण दंष्ट्रा। सर्पविष अस्थियादिः। वृत्तिवान् सर्पग्राही। सर्पविशेषः एवं किमपि अस्ति। पदार्थविभागः व्यालः वक्राशयः। भेदलिङ्गे शठे व्यालः पुंसि श्वापद
सर्पयोः मलोस्त्री पापविट्या। एवं व्यालशब्दे बहुविध अर्थाः सन्ति। अ, भेदलिङ्गे पुनः किमस्ति सर्पे वाचस्पत्यम् इति कोशः किं वदति, सर्प में व्याल शब्द है। हिंसक पशु अमरः, हिंसक पशु में व्याल शब्दः अस्ति। पुनः दुष्ट गजे व्याल शब्दः, चित्रके व्याघ्रे व्याल शब्दः, राजनी राजा में भी व्याल शब्द है, राज। मथुरेशः मथुरा मथुरेशः इति किमपि अस्ति। षठे धूर्ते इत्येवं व्यालशब्दाः विविधक्षेत्रेषु प्रयुक्ताः सन्ति। तर्हि अहः संवत्सरो व्यालः, तत्र व्यालः वि अलम् अलति, विशिष्टेन अलति इति उक्तम्। एकवारं न न अवगतं। विशेषेण अलति, अलति इति शब्दस्य कः अर्थः इति पुनः एकवारं पश्यामि। अन्ते किमपि लभ्यते वा? व्याल नेम् of particular kind of arrangement of army. ओहो, तत् व्यूह इति उच्यते, व्याल इति न। तत्र व्याल नेम् of particular kind of the arrangement of army, the fourth day of war कुरुक्षेत्र, व्यूह। तत्र व्याल इति नास्ति। ओहो, तत्र व्याल इति नाम्ना अपि एकः व्यूहः आसीत् इति। व्याल नाम का भी कोई एक व्यूह था। तर्हि from the hairs of head of Prajapati, the vilest of creatures, Pannaga, creating on the ground, Sarpa, from escaping or uh, fleeting nurture, all have their, so the best Vyala, prodigal iti kimapi asti, the best of a lion, a tiger, a hunting leopard, a prince, lumbago किमपि अस्ति, a kind of metal coal of the number 8 of a man, cat इत्यपि अस्ति। पुनः of the tree किमपि अन्य अन्य नामानि सन्ति। अस्तु, अत्र किमस्ति, and ang before al to aborn, make effort, change it to, and also vyada, व्याडा इत्यपि अत्र उच्यते इति। व्यालः व्याला व्यालम् इति पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे अपि प्रयोगः अस्ति एतस्य शब्दस्य इति दत्तम्। अल अलति विशेषेण आसमन्तात् अलतीति व्यालः, विशेषेण आसमन्तात् अलति। अस्तु, भवतु, एतद्विषये इतोपि सम्यक् अलति इति शब्दस्य सम्यक् रूपेण अनुवादः कथं भवति, ज्ञानं कथम् इति पश्यामः। अस्तु, व्यालः इत्युक्ते अत्र सर्प गृहीतुम् अशक्यत्वात् व्यालः इति दत्तमस्ति। ग्रहण करना बहुत ही मुश्किल है इसको। पुनः तत्र सर्पविषये बहु किमपि उच्यते खलु। सर्पः एव तत्र समुद्रमन्थने कारणमस्ति। पुनः सर्पस्य विषये अस्माकं शरीरं ज्ञानम् इति यद् भवति, कुण्डलिनी शक्तिः इति यद् उच्यते शरीरे, तत् सर्वं सर्पः इत्येवं
सर्पवत् एव तत्र भवति इति कुण्डलिनी शक्ति शरीरे। एवं बहुविध कारणानि सन्ति। तत्र गृहीतुम् अशक्यत्वात् व्यालः, ग्रहण करना अशक्य है। पुनः प्रतीतिः प्रज्ञा, तत्र प्रत्ययः इति अग्रे। प्रत्यय इति शब्दं शृणुमः चेत् किं स्मरणे आगच्छति? तत्र व्याकरणे केचन प्रत्ययाः भवन्ति। व्याकरण में कुछ प्रत्यय होते हैं। सुप् प्रत्ययः, तिङ् प्रत्ययः, एवमेवं विविधप्रत्ययाः भवन्ति। कृत् प्रत्ययाः, तद्धितप्रत्ययाः इत्येवं श्रुतम्। अन्यत्र किमपि श्रुतं वा एतत् प्रत्यय इति विषये? न, अन्यत्र न, व्याकरण न केवल। श्रुतं। तर्हि अत्र एकवारं श्रूयमानमस्ति। प्रतीतिः प्रज्ञा, प्रत्ययः, प्रज्ञानं ब्रह्म इति श्रुतेः अ, इत्येवम् अत्र एतावदेव दत्तमस्ति, इतना ही दिए हैं। प्रतीतिः प्रज्ञा, प्रतीति, प्रतीतिः इत्युक्ते दृश्यते, प्रतीयते इति प्रतीतिः। अत्र एकवारम् अहं कोशेऽपि उद्घाटयम्। प्रतीतिः इत्युक्ते प्रतीतः भवति इत्युक्ते दृष्टः भवति, दिखता है, एवम् अर्थः अस्ति। प्रतीतः भवति, दृष्टः भवति। प्रतीतिः इत्युक्ते दृश्यम् इति। प्रतीतिः ऐसे प्रतीत हो रहा है एवं वदामः खलु। प्रतीतिः वो ये प्रतीति है, एवं दृश्यमानम् अस्ति, ऐसे दिखाई दे रहा है, प्रतीतम् इति। प्रत्ययः इत्युक्ते जो दिखाई देता है, तत् प्रत्ययः इति। प्रतीयते इति प्रत्ययः, प्रतीत होता है इसीलिए वो प्रत्यय है। यथा अ, जाता है, जाता हूँ, खाता हूँ, सर्वत्र ता इति प्रतीयते, इत्यत्र प्रत्ययः इति। अ, खाता था, दौड़ता था, पीता था, सब जगह क्या प्रतीत हो रहा है? सर्वत्र किं प्रतीयते? था इति प्रतीयते हिंदी भाषायां। तर्हि सः प्रत्ययः। तत्र कन्नडभाषायामपि यदि एवं वर्तमानकाले कालीनक्रियापदानि तत्र वदामः चेत् तिन्नुत्तिद्दाने, ओदुत्तिद्दाने, बरेयुत्तिद्दाने, कूरुत्तिद्दाने, ओडुत्तिद्दाने, अत्र समानं किं प्रतीयते? भवती वदतु। हारुत्तिद्दाने, ನಡೆಯುತ್ತಿದ್ದಾನೆ, इद्दाने। तिद्दाने इति समानमस्ति, तत्र प्रतीयते इति प्रत्ययः। तथैव रामः, कृष्णः, गोविन्दः, नरसिंहः, सर्वत्र किं समानं प्रतीयते? अह, सर्वत्र न, अह अह इति अस्ति, तदेव सुप्रत्ययः इति उच्यते। सु इति भवति, तदेव तत्र अह इति अनन्तरं भवति। रामस् इति भवति, अनन्तरं रामः, कृष्णस् कृष्णः, गोविन्दस् गोविन्दः इति भवति। तदेव सुप्रत्ययः स्त्रीलिङ्गे भवति चेत्, स्त्रीलिङ्गः भवति चेत् राम रमा इति एवं भवति। अथवा सु सु औ जस् इति एवं वदन्ति, तत्र एतद् भवतु। पुनः गत्वा, पठित्वा, लिखित्वा, क्रीडित्वा, उक्त्वा, सर्वत्र किमस्ति? त्वा इति एवं भवति। पुनः गन्तुं, पठितुं, लिखितुं, क्रीडितुं, तुमुन् इति कश्चन प्रत्ययः अत्र प्रतीयते। ऐसे प्रतीयते इति प्रत्ययः, प्रतीयते, विधीयते इति प्रत्ययः, प्रतीत होता है और विधान जिसका होता है वो प्रत्यय है। प्रत्यय शब्दस्य एवं अर्थः अस्ति। प्रतीयते, विधीयते इति प्रत्ययः। प्रतीत होता है, विध होता है, इसीलिए प्रत्यय है। एतत् तु व्याकरणस्य विषयः अस्ति।
अस्तु, श्रूयते खलु? तर्हि प्रत्ययः इति नाम भगवतः अस्ति। अधुना सः प्रतीतः भवति इति। सर्वत्र यथा प्रत्ययः, प्रत्यय सारे चार शब्दों में एक ही प्रत्यय जैसे प्रतीत होता है, यथा रामः, कृष्णः, रामेषु, कृष्णेषु, गोविन्देषु, अ, अ, तत्र रामे सुप् इति प्रत्ययः सर्वत्र प्रतीयते। सुप् ऐसा कोई प्रत्यय है, सप्तमी विभक्ति बहुवचन का जो प्रत्यय है सुप् इति। रामेषु, कृष्णेषु, रमासु, अ, गोविन्देषु, जगत्सु, तत्र सुप् इति कश्चन प्रत्ययः सर्वत्र प्रतीयते। सारे अलग अलग शब्दों में एक ही प्रत्यय प्रतीत हो रहा है, इसीलिए वो प्रत्यय है। तथैव सर्वत्र एकम किमपि प्रतीयते, सब जगह कोई एक चीज प्रतीत हो रहा है। यथा एषः शब्दः अस्ति, ये शब्द है, शब्दस्पर्श रूपरसगन्धः इति पश्यामः। सर्वविधेषु शब्देषु किमपि एकं प्रतीयते, सारे विध शब्दों में। यथा वचनम् इति एकं शब्दः इति चिन्तयामः, जो वचन सहित अर्थ को जो जब अ, जैसे समझते हैं, वो एक शब्द है वचनम्। पुनः किमस्ति, अन्य अन्य शब्दाः सन्ति खलु, यथा पक्षीशब्दः, प्राणिशब्दः इत्येवम् अस्ति। विविधानि अक्षराणि, विविधानि पदानि, विविधानि वाक्यानि, एवम् अनन्तशब्दाः सन्ति। किन्तु अनन्तशब्दाः इति गणनां कर्तुम् एषः शब्दः इति ज्ञातुं किमपि समानता अपेक्षते खलु? यही यह शब्द है, इतना तो जानने के लिए कुछ ना कुछ समानता रहना चाहिए सारे शब्दों में। एषः शब्दः इत्येव समानता अस्ति। ये शब्द है कि कान से गोचर होने जैसा सामर्थ्य इस चीज का है, कर्णेन ग्रहीतुं सामर्थ्यः अस्ति, कर्णेन्द्रियेण। तर्हि तत्तु एकः प्रत्ययः अस्ति, सर्वत्र एकं प्रतीयते, सभी प्रकार के शब्दों में एक ही प्रतीत हो रहा है। तथैव शब्देपि, स्पर्शेपि, रूपेपि, रसेपि, गंधेपि, शब्द स्पर्श रूप रस गंध, इन तीनों में भी एकम समानम प्रतीतम भवति, एक ही समान प्रतीत होता है। किम समानम अस्ति? शब्द स्पर्श रूप रस गंधे ज्ञानम इति समानम अस्ति, ज्ञान समान है। शब्दः अस्ति इति ज्ञानम, शब्द है, स्पर्श है, स्पर्शः अस्ति, रूपः अस्ति, रसः अस्ति, गंधः अस्ति इति। है, ये तो समान रूप से प्रतीत हो रहा है। दृश्य रूपेण समानमस्ति, दृश्य रूप से समान है। पुनः अन्यत् यत् किमपि अस्ति, तत्सर्वं ज्ञानरूपेण प्रतीतः भवति, ज्ञान के रूप में प्रतीत हो रहा है सब कुछ। यथा एतत् एतत् ज्ञानम, ये ज्ञान है, सर्वं ज्ञायते खलु, सब कुछ जान रहे हैं हम। यत् किमपि दृश्यते, सुखम अस्ति, दुःखम अस्ति, सर्वं ज्ञायते। ज्ञा इति, ज्ञानम इति सर्वत्र प्रतीयते, सब जगह प्रतीत हो रहा है ज्ञान। तर्हि ज्ञानम इति प्रत्ययः, प्रतीयते इति प्रत्ययः, प्रतीत होता है, इसीलिए वो प्रत्यय है। एवं अत्र अस्ति प्रत्ययः इति शब्दस्य। तर्हि सर्वत्र किं प्रतीयते इत्युक्ते परमात्मैव प्रतीयते, परमात्मैव प्रत्ययः अस्ति, सः प्रत्ययः प्रतीत वही हो रहा है। इत्युक्ते वयं कल्पना कर्तुं शक्नुमः किमपि भिन्न भिन्न, उदाहरणार्थं अ, इत्युक्ते किमपि यत्र कुत्रापि पश्यामः, वयं केवलम् अल्पमेव पश्यामः, कल्पितमेव पश्यामः, कल्पित ही हम देखते हैं। वास्तविक क्या है वो हमें समझ में नहीं आता है। उदाहरणार्थं एकः वृक्षः इत्येव चिन्तयामः चेत् वृक्षस्य समग्रं स्वरूपं वयं न जानीमः, समग्र स्वरूप हम नहीं जानते हैं। इत्युक्ते प्रतीतः तु
परम शक्ति है, कोई परम शक्ति ही प्रतीत हो रहा है सब जगहों में। सर्वत्र स एव अस्ति इति। अहम् अधिकं वक्तुं न शक्नोमि। यावत् मनसि आगतं तावत् उक्तवान्। प्रज्ञानं ब्रह्मा इति उच्यते खलु। ज्ञान ही ब्रह्म है, प्रज्ञान ही ब्रह्म है। आनंदम ब्रह्म, प्रज्ञानं ब्रह्म। तर्हि ज्ञानम् एव ब्रह्म इति। प्रतिभा इत्युक्ते प्रकाशः। प्रकाशः नाम किम् अस्ति? ज्ञानमेव अस्ति। सूर्यप्रकाशः अस्ति तर्हि पदार्थज्ञानं भवति। प्रभा प्रतिभासते सर्वत्र। अ, प्रकाशः इत्युक्ते दर्शनम् इत्येव अर्थः अस्ति। जो दिखाता है वही प्रकाश है। यत् काशयति सः प्रकाशः। जो काशित करता है वही प्रकाश है। तर्हि आत्मा सर्वं काशयति। आत्मा सब कुछ प्रकाशित करता है, इसीलिए वो आत्मा प्रकाशः। तर्हि आत्मा स्वयं तत्र ज्ञानस्वरूपमस्ति। तदेव सर्वं जानाति। सब कुछ वही जानता है जो ज्ञान स्वरूप है। तर्हि सर्वत्र प्रत्ययः। क्षम्यतां, काशयति इत्युक्ते काशते इत्युक्ते दृश्यते इति। काशी इति शब्दस्य अर्थः दर्शनम् इति एवं किमपि अर्थः अस्ति। काशी, काशी, काश्यां हि काशते काशी। काशी सर्वप्रकाशिका। काशी नाम सर्वप्रकाशिका। सब कुछ प्रकाशित करने वाली को काशी कहा जाता है, जो सब कुछ प्रकाशित करता है। तदेव काशी इति। तदेव प्रकाशः इत्यपि। प्रकाशिका, काशिका इत्युक्ते प्रकाशिका, प्रकाशित करने वाली काशिका इत्यर्थः। तदेव उच्यते काश्याम ही काशते काशी। काशी में ही सब कुछ काश काशित होता है, प्रकाशित होता है। काशी, काश्याम इत्युक्ते ललाट स्थानम इति। ललाट के स्थान को काशी कहा जाता है। तर्हि काशी अत्रैव अस्ति शरीरे। शरीर में ही काशी है। तस्यैव प्रतीकरूपेण बहिस्तीर्थम इति। बाहर के तीर्थ, अंदर के तीर्थ, ऐसे दो होते हैं। अन्तस्तीर्थम इति शरीरे अस्ति, बहिस्तीर्थम इति बहिः अस्ति इति उच्यते। तर्हि ज्ञानं, प्रत्ययः, प्रतीतिः। सर्वत्र प्रतीतिः किमस्ति? आत्मप्रतीतिः। तदेव दिनम् अस्ति। सर्वत्र दिनम् अस्ति। सब जगह जो दिन है, प्रकाश है, वो आत्मा ही प्रतीत हो रहा है। आत्मा का ही वो ज्ञान है। यथा सूर्यः एव अत्र सर्वत्र दृश्यते। यथा किंचित जले पश्यामः चेत् जले सूर्यस्य प्रतिबिंबः, तत्र सूर्यः एव दृश्यते। सूर्य ही दिखता है जल में और दर्पण में। तथैव एतत् किंचित स्मूथ नास्ति। किंचित दर्पणं, बहुविध दर्पणानि सन्ति। बहुत सारे दर्पण हैं। यहाँ पत्थर, मिट्टी, सब कुछ एक जैसा दर्पण है। वहां सूर्य ही प्रकाशित हो रहा है, सूर्य ही वहां दिख रहा है। किंतु तदेव स्मूथ, पत्थर को थोड़ा स्मूथ कर लेते हैं तो और स्पष्ट रूप से सूर्य एक ही दिखता है। तर्हि इत्युक्ते सूर्यस्य प्रकाशः एव तत्र सूर्यः प्रतिफलति। सूर्य के जो प्रकाश है वही प्रतिफलित हो रहा है सब जगह से, हर एक वस्तुओं से। तर्हि इत्युक्ते तथैव एतत् जगति यत्किमपि वयं पश्यामः, आत्म प्रकाश प्रतिफलितमेव अस्ति। आत्म प्रकाश से प्रतिफलित ही वस्तु को, हाँ, मतलब ज्ञान को हम देख रहे हैं। आत्मा इति प्रकाशम यदस्ति तदेव सर्वत्र पतितमस्ति। सब जगह गिरा हुआ है, उसी से प्रतिफलित। यथा शब्द स्पर्श रूप रस गंध इति तत् प्रकाशः यदि प्रतिफलति तर्हि एव शब्दज्ञानं, स्पर्शज्ञानं, रूपज्ञानं, रसज्ञानम् इति। आत्मप्रकाशप्रतिफलितं ज्ञानम् इत्युक्ते वयं किं पश्यामः? सूर्यप्रकाशमेव अत्र पश्यामः जगति। सूर्यप्रकाश ही हम देख रहे हैं। प्रतीत क्या हो रहा है? सूर्यप्रकाश ही प्रतीत हो रहा है। चंद्रमा कथम प्रतीयते? चंद्रमा किस लिए प्रतीत हो रहा है? सूर्यप्रकाशेण खलु।
सह प्रतीयते। सूर्य प्रकाश से ही चांद प्रतीत होता है, सूर्य प्रकाश से ही हमारे पृथ्वी में विद्यमान सारे वस्तुएं प्रतीत होते हैं। तथैव स्थूलं भवतु सूक्ष्मं भवतु यत्किमपि भवतु, जगति यत्किमपि अनुभूयते ज्ञायते तत्सर्वम् आत्मप्रकाशेण सर्वं प्रतीयते। इत्युक्ते आत्मप्रकाशैव सर्वत्र प्रतीयते इति प्रत्ययः। इति प्रत्ययशब्दस्य कथम् अर्थः अस्ति इति सम्यक् अस्ति। अस्तु, एतावत् तत्र प्रत्ययः पुनः सर्वदर्शनः इति अन्तः। सर्वाणि दर्शनात्मकानि अक्षीणि अस्य यस्य स सर्वदर्शनः। सर्वाणि दर्शनात्मकानि, सब कुछ देखने जैसा आँख जिसका है वो सर्वदर्शनः। सब कुछ देखने वाला या सब कुछ देख सकता है जो, सर्वात्मकत्वात् सबके आत्मा होने के कारण। विश्वतश्चक्षुः, विश्वतः चक्षुः, उसका चक्षु विश्वतः, विश्व संपूर्ण विश्व में है। विश्वाक्षम् इति, विश्वाक्षो विश्वसंभवः इत्येवं विश्वाक्षं तत्र नारायण उपनिषत् इति अस्ति। तत्र किमस्ति, अथ पुरुषो ह वै नारायणो कामयत प्रजा सृजयेति। विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् इत्येवं वेदमन्त्राणि आगच्छन्ति। तर्हि विश्वतश्चक्षं विश्वाक्षं विश्वसंभवं नारायणं देवम् अक्षरं परमं पदम् इत्येवम् अस्ति। विश्वाक्षः इति विश्व के नेत्र, तर्हि सर्वदर्शनः, सब कुछ देखने वाला। भगवद्विषये चिन्तनम् अधिकं कर्तव्यं, किञ्चिदपि न क्रियते। तत्र एतत् भवतु, भगवच्चिन्तनं कर्तुं सहकारी भवतु इत्येवम् उक्त्वा अत्र विरमामि। अग्रे आम्। अग्रिमं श्लोकं पश्यामः, एतदपि किञ्चित् अवलोकयामः। अस्तु, किमपि आम्। वक्तव्यमस्ति वा? नास्ति। अग्रे अस्ति अजः सर्वेश्वरः सिद्धः, सिद्धिः सर्वजित् सर्व सर्वाधिरच्युतः, सर्वाधिरच्युतः वृषा कपिरमेयात्मा, वृषा कपिः अमेयात्मा सर्वयोगविनिःसृतः इति। तत्र सेंचुरी जायमानम् अस्ति नाम्ना, 100 नाम हो रहे हैं। तर्हि आम्। दशम दशमे एकं भागं वयं समापयन्तः स्मः। 10 में 10 में एक, आम्, सत्यम्। दशभागेषु एकम् इत्युक्ते सहस्रनामेषु शतनामानि सम्पन्नानि चेत् एवमस्ति। आम्। अस्तु, समापयामः। धन्यवादः। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु। धन्यवादः। धन्यवादः।